श्रीगुरुभ्यो नमः। हरिः ॐ गणनां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः शृण्वन्नोतिभिस्सेदसादनम् प्रणो देवी सरस्वती वाचभिर्वाजनीवती धीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः। हरिः ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः हिरैरङ्गैः स्तुष्टुभागुं सस्तनूभिः दशेम देवहितं यदायुः इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि केवलं हर्तासि त्वमेव केवलं हर्तासि सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं सत्यं वच्मि भवक्तारम् अवतारम् अवानुचानमवशिष्यम् अवपुरस्तात् अवदक्षिणातः मां पाहि पाहि समन्ताङ्मयस्त्वं चिन्मयः आनन्दमयस्त्वं ब्रह्ममयः त्वं ज्ञानमयो विज्ञानमयोऽसि चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यते जगदिदं त्वयि प्रत्येति भूमिरापो नलो निलो नभः चत्वारि वाक्पदानि गुणत्रयातीतः अवस्थात्रयातीतः देहत्रयातीतः कालत्रयातीतः मूलाधारस्थितोऽसि नित्यं शक्तित्रयात्मकः मां योगिनो ध्यायन्ति नित्यं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुवरोम् गणादि एं पूर्वमुच्चार्य वर्णादि एं तदनन्तरम् अनुस्वारः परतरः हेन्दुलसितम् आरेण रुद्धम् एतत्तव मनुस्वरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् इन्दुरुत्तररूपम् आधः सन्धानम् संहिता सन्धिः ईशा गणेशविद्या गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलब्धाङ्गं रक्तपुष्पैः सुपूजितम् अनुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं दशष्ट्यादो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशने शिवसुताय वरदमूर्तये नमः ॐ निधनपतये नमः निधनपदान्तिकाय नमः योगाय नमः लिङ्गाय नमः हिरण्याय नमः लिङ्गाय नमः नमः लिङ्गाय नमः लिङ्गाय नमः लिङ्गाय नमः भवाय नमः लिङ्गाय नमः भवाय नमः लिङ्गाय नमः लिङ्गाय नमः लिङ्गाय
నమః బలాయ నమః లింగాయ నమః ఆత్మాయ నమః లింగాయ నమః పరమాయ నమః లింగాయ నమః ఏతత్ సోమస్య సూర్యస్య సర్వలింగస్థాపయతి పాణిమంత్రం పవిత్రం సద్యో జాతం ప్రపద్యామి సద్యో జాతాయ వై నమో నమః భవే భవేనాతి భవే భవస్వమాం భవోద్భవాయ నమః వామదేవాయ నమో జ్యేష్ఠాయ నమశ్రేష్ఠాయ నమో నమఃకాలాయ నమఃకల వికరణాయ నమో బల వికరణాయ నమో బలాయ నమో బలప్రమథనాయ నమః సర్వభూతగమనాయ నమో నమః ఘోరేభ్యో ఘోరేభ్యో ఘోరఘోరతరేభ్యः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे अस्तु सदा शिवो पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि रुद्र प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि रुद्र प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि प्रचोदयात् पुरुषाय विद्महे चक्रतुंडाय धीमहि प्रचोदयात् पुरुषाय विद्महे सुवर्णपक्षाय धीमहि गरुड प्रचोदयात् पुरुषाय विद्महे महासेनाय धीमहि षण्मुख प्रचोदयात् आत्मनाय विद्महे हिरण्यगर्भाय धीमहि ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि विष्णु प्रचोदयात् जनकाय विद्महे तीक्ष्णतग्रष्टाय धीमहि प्रचोदयात् आस्कराय विद्महे महद्युतिकराय धीमहि आदित्य प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि अग्नि प्रचोदयात् महादेवी च विद्महे विष्णुपत्नेश्च धीमहि लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि दुर्गे प्रचोदयात् ईश्वराय विद्महे सत्यदेवाय धीमहि सर्व प्रचोदयात् रामाय विद्महे आत्मा रामाय धीमहि प्रचोदयात् आञ्जनेयाय विद्महे रामदूताय धीमहि प्रचोदयात् ओम सहस्रशीर्षं देवं विश्वाक्षं विश्वशंभुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमः नित्यं विश्वं नारायणं हरम् विश्वमेवेदं पुरुषत्तद्विश्व उपजीवते विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतं नारायणं महाग्नेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः यश्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा बहिष्वतत्सर्वं व्याप्य नारायणस्थितः अनन्तमप्रियं कविकुं समुद्रेन्तं विश्वशंभवम् पद्मघोषप्रतीघासकं हृदयं चाप्यतोमयोनिश्चाभिधस्तान्तराभ्यामुपरितिष्ठते नाराकुलं भातविश्वस्यायतनं महत् तदकं जलाविस्तरं भत्याघोषधन्यवम् तस्य मध्ये महानग्निर्विश्वार्चर्विश्वतोमुखः शोक्रभुग्विदन्तिष्ठन्नाहारभजनः कविः रश्मयस्तस्य सन्तता वैदिष्वन्देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः देवारशोकवत्तन्वे भेदाभा आस्वत्थणोपमा शिखाया मध्ये परमात्मा विवस्थितः स ब्रह्म स शिव स हरिसेन्द्र श्रोक्चर परमेश्वराड परं ब्रह्मवृन्दं ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः विद्महे वासुदेवाय धीमहि विष्णु प्रचोदयात् ओम जातवेदसे सुनवाम सोम मराति यतो नितः दिवेदः अग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले दुष्टां देवीं शरणमहं प्रपद्ये सुतरसरसेर्म अग्ने त्वं पारयानभ्यो अस्मान् स्वस्तिभिरति दुर्गान् विश्वा बहुलान उर्वी भवाधोकायतनयाय संयो विश्वानिनो दुर्गः जातवेदस्यं दण्डनावादुरितादिवर्षे गृणानोष्माकम्भोध्यविता तरुणामृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमा सदस्थात् दुर्गानि विश्वाक्षामद्देवो रत्नोजिगमेभ्योत्परेषुतनाच्चहोतानव्यचतस्य विप्रयस्वासुभ्यं च सौभगमागिजस्वाभिर्जुष्टमहि जोनिषिक्तं तवेन्द्रविष्णोरणसञ्चरेमां कात्यायनाय विद्महे कन्याकुमारी धीमहि दुर्गे प्रचोदयात् मेधा देवी जुषमाणा न आघात्
पुष्पाशि भद्रा सुमनस्यमाना वयाजुष्ठानुदमाना दुरुक्तान् बृहत्पदेम विदते सुवीरा वयाजुष्टरशिर्भवति देभित्वया ब्रह्मागतश्रेरुदत्वया वयाजुष्टश्चित्तं विन्दते वसुसानो सुसद्भद्रविणो न मेधे मेधा महेन्द्रो ददातु मेधान् देवी सरस्वते मे अश्विना उपावादत्तां पुष्करद्रजा अप्सरासु जया मेधा गन्धर्वेषु जयन्मनः मेधा सरस्वती समां मेधा सुरभिर्जुषतागु स्वाहा मेधासुरभिर्विश्वरूपा हिरण्यवर्णा जगतीजगम्याम् ऊर्जस्वती पयसा पिन्वमाना समां मेधा सुप्रतीकादुषन्ता मयि मेधामय प्रजामयि अग्निस्तेजो ददातु मयि मेधामय प्रजा इन्द्रियं ददातु मयि मेधामय प्रजां यो भ्राजो ददातु हंसाय विद्महे परमहंसाय धीमहि हंसः प्रचोदयात् कर्मणा न प्रजया धनेन त्यागेनैकेऽमृतत्वमानशुः निहितं गुहायां विप्राजदेदत्यदयो विशन्ति वेदान्तविज्ञानसनच्चिदार्था सन्न्यासयोगाद्यतयः ब्रह्मलोके तु पराहान्तकाले परामृतात् परिमुच्यन्ति सर्वे अक्षरं विपापं परमेश्वबोधं यत्पुण्डरीकं पुरमत्यदग्गस्तम् तत्राभिदह्रं गगनं विशोगस्तस्मिन् यदन्तस्तदुपासितव्यम् ओ वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य परसमहेश्वर ॐ नमो भगवते रुद्राय रुद्रमन्योतो धैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यादृशुभतमा शिवं बभूवते तनहो यादरव्यायादपदयानो रुद्रमिणय याते रुद्रशिवादनूरघोरापापकाशिनी दयानस्तनुभासिन्तमया गिरिशन्तापिजागशी यामिषं गिरिशन्तहस्ते वर्षस्तव शिवां गिरिधृतां कुर्माहिकं से पुरुषं जगते यवेण वचसाद्भागिरिशात् शावदामसे यदा न सर्वमिज्जगत यक्ष्मकुं समनासते अद्य बोधविभक्ता प्रथमो देव्योऽभिषके अहीकुश्च सर्वाहाञ्जम्बयन्दर्व आच्चयातु धान्या ताम्रो अरुणतो बभ्रस्व मङ्गलः ये क्षेमागुं रुद्राभितो लक्ष्यश्रुता सहस्रतो वैशाखुं मेढयिमहे सौव्यो वसर्पदिने लघ्रीभो विलोहितः गोपादृशन्नदृशन्नधार्यः उदयनं विश्वा भूतानि सदुष्टो मृडयार्जुनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय भीडुषे असो ये अस्य सत्त्वानुहं देभ्यो करन्नमः नमुञ्च तन्वनस्तमुपयोराग्नियोर्जाम् यासुदेहस्तेषमपराधा भगवो अवदत्त धनुस्त्वं सहस्राक्षरदेशुते निशीलशल्याणामुखा शिवो न सुमना भव विज्यन्तनर्गवर्धिनो विशल्यो बाणवागुं उत अनेशन्नस्तेषु महापुरुषनिषङ्गति याते हेतिर्मे दुष्टभस्ते बभूव धेनुनो दयास्मान् विश्वतस्तु एक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नाथाय दुष्टमे उभाभ्यामुदते नमो बाहुभ्यां तपदन्वने परिषेदन्वनो हेतिरस्मान् विणक्तु विश्वतः अथो ये दुस्तवारे अस्मन्निदेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ हर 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 ॐ नमः सोमाय रुद्राय नमः धाम्राय दारुणाय नमः शुभशुभदये नमो उग्राय भीमाय नमो अग्रे वदाय दूरे वदाय नमो अन्त्रे जानीयते नमो अभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे तमयो भवे नमः शङ्कराय नमस्कराय नमः शिवाय शिवतराय नमः तेजाय गोल्याय नमः भार्याय नमः प्रधरणाय सोत्तरणाय नमः थार्याय नमः शश्वाय सुषेन्याय नमः सुगत्याय सुप्रभाख्याय च ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात् सञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे यन्ता च मे धर्ता च मे श्रेयमश्च मे श्रुतिश्च मे विष्णुश्च मे महश्च मे संविश्च मे घोश्च मे प्रदोश्च मे श्रीरञ्च मे लयश्च मरुतञ्च मे अमृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवादुश्च मे ध्वञ्च मे नमित्रञ्च मे भयञ्च मे सुदञ्च मे शयनञ्च मे सूषाच मे सुदञ्च मे
सहस्रशीर्षा पुरुषः सहस्रपात् भूमिं विश्वतो भृत्वा दशाङ्गुलम् पुरुष एवेदकं सर्वम् अमृतत्वस्य शानः यथा बाणस्य महिमा आदोस्य विश्वभूतानि पादोर्तोदयेत् पुरुषः उदो विश्वं वक्रामद तस्मात् विराड जायत तदादोऽत्यरिष्यत पुरुषेण अभिषः अस्यासीधाज्यम् सप्तास्यासन् परितयः एवायत्यज्ञम् धन्वानाः तं यज्ञम् बर्हिषि प्रोक्षन् पुरुषं जातमकृतः देवा यजन्त तस्मादज्ञात् सर्वोदः अशोकस्तागश्चक्रे वायव्यान् तस्मादज्ञात् सर्वोदः छन्दागुंसजग्जुरे तस्मादस्माजायन्त मोहजग्जुरे तस्मात् पुरुषं व्यततुः मुखं किमस्य कौ बाहो ब्राह्मणोऽस्य मुखमासे पूर्वोदस्य त्वैश्चः ब्रह्मामनसो जातः राजेन्द्रस्याग्निश्च आभ्यामासिदन्तरिक्षम् भूमिर्दिशस्तोत्रात् एकाकमेदं पुरुषं महान्तम् सर्वाणि रूपाणि भजित्यधीरः आगापुरस्ताद्मुदा जहार एवं विद्वान्नमृत हि भवति अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवा हनागं महिमानि सृजन्ते ॐ नमो नारायणाय विश्वकर्मणः समवर्ततादि तत्पुरुषस्य विश्वमाजानमग्रे आदित्यवर्णं तमसः परस्तात् अन्यः पन्था विद्यते यनाय अजायमानो बहुधा विजायते फलेऽर्थेनां पदमिच्छन्ति वेदसः ओ देवानां पुरोहितः नमो ऋचाय ब्राह्मय अग्रे ततब्रुवन् सदेवासन्वसः होरार्त्रे पार्श्वे अश्विनो व्याक्तम् मनिषाणाम् अच्छय्योरावृणीमहे दातुं यज्ञपतये स्वस्तिर्मानुषेभ्यः नो अस्तुद्धिपते ॐ शान्ति शान्ति शान्तिः योपां पुष्पं वेद प्रजावाहान् पशुमान् भवति चन्द्रमापां पुष्पं प्रजावाहान् पशुमान् भवति एवं वेद आयतनवान् भवति चन्द्रमापामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति एवं वेद आयतनं वेद आयतनवान् भवते आयतनवान् भवते अग्नेरायतनं वेद आयतनवान् भवते अग्नेरायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते वायुर्वापामायतनम् आयतनवान् भवते यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद आयतनं वेद आयतनवान् भवते आयतनवान् भवते आयतनं वेद आयतनवान् भवते अमुष्यतपद आयतनवान् भवते यो पापायतनं वेद आयतनवान् भवते चन्द्रमापामायतनम् यश्चन्द्रमसायतनं वेद आपो वै चन्द्रमसायतनम् एवं वेद
ఆయతనవాన్ భవతే నక్షత్రాణి వా అపామాయతనం ఆయతనవాన్ భవతే నక్షత్రాణాం ఆయతనం వేద ఆయతనవాన్ భవతే ఓ వై నక్షత్రాణాం ఆయతనం ఆయతనవాన్ భవతే ఏవం వేద యోపామాయతనం వేద ఆయతనవాన్ భవతి పర్జన్యో వా పామాయతనం ఆయతనవాన్ భవతి పర్జన్యస్యాయతనం వేద ఆయతనవాన్ భవతి ఆపో వై పర్జన్యస్యాయతనం ఆయతనవాన్ భవతి ఏవం వేద ఆయతనం వేద ఆయతనవాన్ భవతే సంవత్సరో వా అపామాయతనం ఆయతనవాన్ భవతే సంవత్సరస్యాయతనం వేద ఆయతనవాన్ భవతే వై సంవత్సరస్యాయతనం ఆయతనవాన్ భవతే ఏవం వేద యోప్సునాభం ప్రతిష్ఠితాం వేద ప్రతిష్ఠతే రాజాదిరాజాయ ప్రసయ్యసాయినే నమో వయం వై శ్రవణాయ కుర్మహే త్వమేకామాన్ కామకామాయ మహ్యం కామేశ్వరో వై శ్రవణో దదాతు కుబేరాయ వై శ్రవణాయ మహారాజాయ నమః తచ్చయ్యోరావృణీమహే గాతుం యజ్ఞాయ గాతుం యజ్ఞపతయే దైవీ స్వస్తిరత్నః ధర్మానుషేభ్యః జగాదు వేదం తన్నో అస్తు ద్విపదే చతుష్పదే శాంతి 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 భవతు భునక్తో వీర్యం కరవావహై నామదేతమస్తు వా విద్విషావహై ఓం శాంతి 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 హరి ఓం యదక్షరపదభ్రష్టం మాత్రాహీనం దయద్భవేత్ తత్సర్వం క్షమ్యతాం దేవనారాయణి నమోస్తుతే విసర్గబిందుమాత్రాణి పదపాదాక్షరాణి చ న్యూనాని చాతిరిక్తాని సమస్తదా ఈశ్వరः అపరాధసహస్రాణి క్రియంతే హర్నిశం మయా దాసోऽయమితి మత్వా సమస్తదా ఈశ్వరः అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్యభావేన రక్ష రక్షతా ఈశ్వరः హరి ఓం దత్తాత్రేయ సాయీశ్వరార్పణమస్తు శ్రీ గురుభ్యో నమః హరి వినాయక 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 విశ్వాధార వినాయక విశ్వాధార వినాయక
గురుచరణం రఘుమా శంకరిమా శంకరిమా రఘుమా శంకరిమా भंडारी बाबा शिव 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 साई बाबा भोला भंडारी बाबा शिव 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 साई बाबा भोला भंडारी बाबा शिव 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 साई बाबा भोला भंडारी बाबा शिव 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 साई बाबा रक्षक दीन दयाला पतित पावन साई बाबा रक्षक दीन दयाला पतित पावन साई बाबा भोला भंडारी बाबा शिव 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 साई बाबा भोला भंडारी बाबा शिव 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 साई बाबा योगेश्वर साई मुरारी योगेश्वर हेत पुरारी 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 ज्ञानंद ब्रह्मानंद प्रेमानंद साई बाबा ज्ञानंद ब्रह्मानंद प्रेमानंद साई बाबा आनंद ब्रह्मानंद प्रेमानंद साई बाबा ज्ञानंद ब्रह्मानंद प्रेमानंद साई बाबा भोला भंडारी बाबा शिव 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 साई बाबा भोला भंडारी बाबा शिव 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 साई बाबा रक्षक दीन दयाला पतित पावन साई बाबा रक्षक दीन दयाला पतित पावन साई बाबा भोला भंडारी बाबा शिव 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 साई बाबा भोला भंडारी बाबा शिव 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 साई बाबा योगेश्वर साई मुरारी योगेश्वर हेत भंडारी बाबा शिव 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 साई बाबा यदुनंदा आनंदानंद गोपाला यदुनंदा आनंदानंद गोपाला आनंदानंद गोपाला आनंदानंद गोपाला राधे राधे गोविंद हरे गोपाला राधे राधे
సాయి జననీ మా
नमः पार्वती पतये हर हर नमः पार्वती पतये हर हर नमः पार्वती पतये हर हर
श्याम धुन लागी नाच नाच कर प्रभु गुण गाए राम भक्त महावीर हनुमान नाच नाच कर प्रभु गुण गाए राम भक्त महावीर हनुमान नाच नाच कर प्रभु गुण गाए राम भक्त महावीर हनुमान जय जय राम सीताराम जय जय राम राजा राम जय जय राम सीताराम जय जय राम राजा राम राम भक्त महावीर हनुमान शांति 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 समस्त लोका
समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की।